Namo Namaha everyone. Suprabhatam. Welcome to the Sanskrit Express channel, Standard 8, Sanskrit Sampurna Sayukta, topic Sahayakaha. Today we are going to see Sahayakaha. Now, what is the meaning of Sahayakaha? That means instruments. The Tritiya Vibhakti indicates the instrument or means by which the action is done. In this lesson, the form of Tritiya Ekvachan like Sudakhandena with a piece of chalk, Charanena with a foot have been used to explain the use of the Tritiya Vibhakti. Similarly, some indeclinables like Saha means with, Vina means without are used with the Tritiya Vibhakti. Now let us see some examples. Saha Sudakhandena likhati. He is writing with a piece of chalk. Aham charanena tadayami. I kick with my foot. Aham chamasena khadami. I eat with a spoon. Sahastena vadayati. She plays a drum with her hands. Krutihi. शिक्षकः एकैकं शब्दं वदति यथा हस्तः हस्तेन दन्तकूर्चः दन्तकूर्चेण चरणः चरणेन मार्जकः मार्जकेन दन्तः दन्तेन कर्णः कर्णेन स्यूतः स्यूतेन दीपः दीपेन सङ्गणकः सङ्गणकेन कलशः कलशेन तालः तालेन खड्गः खड्गेन बाणः बाणेन. Now next, सः यानेन गच्छति. He is going in a vehicle. अहं मुखेन वदामि. I am speaking with my mouth. सा वस्त्रेण मार्जयति. She is cleaning with the duster. मर्कटः व्यञ्जनेन वीजयति. The monkey is fanning with fan. कृतिः शिक्षकः शब्दं वदति छात्राः शब्दरूपं वदन्ति. Teacher will say a word from the following list and student will respond by saying the tritiya ekavachanam. यथा नेत्रं नेत्रेण वाहनं वाहनेन जलं जलेन वस्त्रं वस्त्रेण यन्त्रं यन्त्रेण व्यजनं व्यजनेन पुस्तकं पुस्तकेन भाण्डं भाण्डेन शस्त्रं शस्त्रेण. Now next, सा मापिकया आलिखति. She is drawing a line with a ruler. बालिका छुरिकया कर्तयति. The girl is cutting the fruit with a knife. माता वेल्लन्या रोटिकाः करोति. Mother is making chapatis with a rolling bean. बालकः कुप्या दुग्धं पिबति. The child is drinking milk in a bottle. कृतिः शिक्षकः शब्दं वदति छात्राः शब्दरूपं वदन्ति. यथा शाटिका शाटिकया रोटिका रोटिकया पुस्तिका पुस्तिकया नलिका means tube or straw नलिकया उत्पीठिका उत्पीठिकया शर्करा शर्करया गुलिका गुलिकया पुत्तलिका पुत्तलिकया कुञ्चिका कुञ्चिकया नदी नद्याः नदी नद्या मार्जनी मार्जन्या अंगुली अंगुल्या पुनः पूरणी पुनः पूरण्या अंकणी अंकन्या कर्तरी कर्तर्या घटी घट्या. भाषाभ्यासः वाक्यानि पूरयत. महिला द्रोणी जलं
आनयति, महिला द्रोण्या जलम् आनयति, बालकः चमस खादति, बालकः चमसेन खादति, सा हस्तरोटिकां खादति, सा हस्तेन रोटिकां खादति, सः दण्ड ताडयति, सः दण्डेन ताडयति, सा जलमुखं प्रक्षालयति, सा जलेन मुखं प्रक्षालयति, अहं कुञ्चिका तालम् उद्घाटयामि, अहं कुञ्चिकया तालम् उद्घाटयामि, सः सः मीन्स विथ, मंदारः निनादेन सह खेलति, मंदार is playing with निनाद, शिक्षिका छात्रया सह श्लोकं पठति, the teacher is reciting the words with her student, नीला मोहिन्या सह पुस्तकं पठति, नीला is reading a book along with मोहिनी, वीणा वीणा means without, मत्स्याः जलेन विना न जीवन्ति, fish is do not live without water, बालकः लड्डुकेन विना किमपि न खादति, now लड्डुकेन means except laddus, this child does not eat anything except laddus, वृद्धः उपनेत्रेण वीणा न पठति, the old man does not read without specs, शिक्षकः छात्रान् प्रश्नं पृच्छति, त्वं केन सह त्वं केन सह लिखसि, क्रीडसि, खादसि, स्वमित्रस्य नाम योजयित्वा वा छात्रः उत्तरं वदति। टीचर एक्टिविटी अस्ति, द टीचर आस्क्स द स्टूडेंट त्वं केन सह लिखसि, क्रीडसि, खादसि, टू विच स्टूडेंट रिप्लाई यूजिंग तृतीया विभक्ति of name of his friend. Now let us see the new song. Gayata Nandata. रामः याति रामः याति सीतया सह सीतया सह, कुत्र सह याति कुत्र सह याति, शरयुनदीं शरयुनदीं, कृष्णः याति कृष्णः याति राधया सह राधया सह, कुत्र सह याति कुत्र सह याति, यमुना नदीं, विठ्ठलः याति विठ्ठलः याति, रुक्मिण्या सह, कुत्र सह याति, चंद्रभागाम. I hope you have enjoyed this song, and in next class we are going to learn the new topic. Till then, stay safe, stay tuned. धन्यवादः.